वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। हरिः ॐ। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदश्वं मरुतः पृश्निमातरः शुभं जावानौ विदथे कुजगमायाः अग्निर्जिह्वा मन्नवाः सुरक्षसो विश्वैनौ देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यशेमहि देवहितं जदायुः शतमिन्नो शरदौ अन्ति देवा जतरा शकरा जरसं तनो नाम पुतरासौ जतरा पितरौ भवन्ति मानौ मदियारीरिखतां युर्गन्तौः अदितिद्यौरदितिरन्तरिक्षः मदित्रिमाता सपिता सपुत्राः विश्वे देवा अदितिः पञ्चजना अदित्रिजातमदिति जानत्वम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः। ॐ शान्तिः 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 सुशान्तिर्भवतु। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि, भवं भवानी सहितं नमामि। नमः पार्वती पतये हर।